श्रीसिद्धिदात्री कवचम्। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्। ऐं बीजं मां हृदयो। ह्रीं बीजं सदा पातु नभोगृहो च पादयो। ललाटकर्णौ श्रीं बीजं पातु। क्लीं बीजं मां नेत्रं घ्राणो। कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो। ओंकारः पातु शीर्षो माम्।
ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु, नभोगृहो च पादयो, ललाटकर्णौ श्रीं बीजं पातु, क्लीं बीजं मां नेत्रं घ्राणौ, कपोलचिबुको हसौ पातु, जगत्प्रसूत्यै मां सर्ववदनो, ओंकारः पातु शीर्षो माम्, ऐं बीजं मां हृदयो, ह्रीं बीजं सदा पातु,
नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु
क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु
जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम्
ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु
नभोगृहो च पादयो ललाटकर्णौ श्रीम्बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु
क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु
जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभो गृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणो कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम्
ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो ओंकारः पातु शीर्षो माम् ऐं बीजं मां हृदयो ह्रीं बीजं सदा पातु नभोगृहो च पादयो ललाटकर्णौ श्रीं बीजं पातु क्लीं बीजं मां नेत्रं घ्राणौ कपोलचिबुको हसौ पातु जगत्प्रसूत्यै मां सर्ववदनो श्रीसिद्धिदात्री कवचं श्रीसिद्धिदात्री देव्यार्पणमस्तु। ॐ श्रीसिद्धिदात्र्यै नमः।